अभंगुरतनुत्विषां बलयिता शतैर्विद्युतां कलिन्दगिरिनन्दिनी तटसुरद्रुमालम्बिनी मदीयमतिचुम्बिनी भवतु कापि कादम्बिनी। गत सप्ताहे रसगंगाधरे काव्यकारणस्य प्रतिभायाः कारणं विचारयितुं प्रारब्धम्। तत्र पूर्वम् उक्तं यत् प्रतिभायाः कारणं क्वचित् विलक्षणम् अदृष्टं भवति। यद अदृष्टं देवता पुरुष प्रसादादिना जन्यते। एवं अदृष्ट विशेषस्य प्रतिभां प्रति कारणता अस्ति इति पूर्वं प्रतिपादितम्। व्युत्पत्त्यभ्यासौ अपि प्रतिभायाः कारणम् इत्यपि पूर्वं विचारितम्। अद्य केवलस्य अदृष्टस्य प्रतिभां प्रति कारणता निराक्रियते। व्युत्पत्त्यभ्यासयोः अपि प्रतिभां प्रति कारणता साध्यते। तत्र रसगंगाधरस्य वाक्यं वर्तते, नापि केवलम् अदृष्टम् एव कारणम् इति अपि शक्यं वदितुम्। केवलस्य अदृष्टस्यैव प्रतिभां प्रति कारणता अस्ति इति न वक्तुं शक्यते। अपितु व्युत्पत्त्यभ्यासयोः अपि प्रतिभां प्रति कारणता अस्ति। केवलात् अदृष्टादेव प्रतिभा न भवति, अपितु व्युत्पत्त्यभ्यासाभ्याम् अपि प्रतिभा भवति। तन्नापि केवलम् अदृष्टम् एव कारणम् अस्ति प्रतिभायाः इति अपि वदितुं न शक्यम्। अपि शब्देन ग्राह्यं कि व्युत्पत्त्यभ्यासौ एव प्रतिभां प्रति कारणम् इत्यपि न शक्यं वक्तुम्। व्युत्पत्त्यभ्यासौ एव कारणम्, अदृष्टम् एव कारणम् इति न वक्तुं शक्यते। अपितु अदृष्टम् अपि कारणं भवति, व्युत्पत्त्यभ्यासौ अपि कारणं भवतः। तो अपि शब्देन एतद् वाक्यं समुच्चीयते कि व्युत्पत्त्यभ्यासयोः एव केवलयोः कारणत्वम् अस्ति। केवलो व्युत्पत्त्यभ्यासो एव कारणम् इति वदितुं न शक्यम्। एवं अदृष्टम् एव कारणम् इति वक्तुं न शक्यते। कथं? तत्र लोके दृश्यते कश्चित्
कंचित कालम यावत कवितां कर्तुं समर्थः न भवति, किंतु यदा तस्मिन् व्युत्पत्तिः भवति, बहुज्ञता भवति, लोकशास्त्राद्यनुभव जन्यः संस्कारः भवति, सोऽभ्यासं करोति, तदा तत्र प्रतिभायाः जन्म अनुमीयते। यतो हि कंचित कालम यावत् काव्यकरणे यह असमर्थः अस्ति, किंतु कालांतरे दृश्यते स एव काव्यकरणे समर्थः जातः। तर्हि काव्यरूप कार्येण अनुमीयते यत् तस्मिन् प्रतिभा जाता। तत्र प्रतिभा तु पूर्वं न आसीत्, किंतु स व्युत्पत्त्यभ्यासं कृतवान्, यतः प्रतिभा जाता। व्युत्पत्त्यभ्यासानन्तरं प्रतिभोत्पत्तिः दृश्यते, तेन व्युत्पत्त्यभ्यासयोः प्रतिभां प्रति कारणता कल्प्यते। तदेव उच्यते कियन्तञ्चित् कालं काव्यं कर्तुम् अशक्नुवतः असमर्थस्य कस्यचित् पुरुषस्य कथमपि येन केनापि प्रकारेण संजातयोः व्युत्पत्त्यभ्यासयोः संजातयोः उत्पन्नयोः सतोः यदा व्युत्पत्त्यभ्यासौ उत्पन्नौ भवतः, तदा प्रतिभायाः प्रादुर्भावस्य दर्शनात्, प्रतिभायाः प्रादुर्भावः तत्र दृश्यते, ज्ञायते। काव्यरूप कार्येण अनुमीयते यदत्र प्रतिभा अस्ति। ऐसा प्रतिभा कदा जाता? यदा अयं पठितुं प्रारब्धवान्, काव्य कर्तुं प्रारब्धवान्, तदा अभ्यासः कृतः अनेन, तदा प्रतिभा जाता। व्युत्पत्त्यभ्यास संबंधे सति प्रतिभायाः उत्पत्तिः दृश्यते। अतः अत्र व्युत्पत्त्यभ्यासयोः प्रतिभां प्रति कारणता कल्पनीया इति पंक्तेः स्वारस्यं वर्तते। पुनः अत्र पूर्वपक्षः उपस्थाप्यते यत् नहीं, यत्र व्युत्पत्त्यभ्यासानन्तरं प्रतिभोत्पत्तिः दृश्यते, तत्र एवं कल्पना करणीया यत् तत्र जन्मांतरीयम् अदृष्टम् आसीत्। तो जन्मांतरीयम् अदृष्टं तु प्रतिभायाः कारणम् आसीत्, किंतु व्युत्पत्त्यभ्यासो न आस्ताम्।
अतः व्युत्पत्त्यभ्यासाभावेन विद्यमानमपि अदृष्टं प्रतिभां जनयितुं समर्थं न आसीत्। यतो हि अस्माकं मते अदृष्टस्य व्युत्पत्त्यभ्यासयोश्च सम्मिल्य एव प्रतिभा जनने सामर्थ्यं स्वीक्रियते। शक्ति व्युत्पत्त्यभ्यासानां प्रतिभां प्रति कारणत्वं दंडचक्रादि न्यायेन क्रियते मन्यते। अतः यत्र व्युत्पत्त्यभ्यासानन्तरं प्रतिभोत्पत्तिः दृश्यते तत्र एवं कल्पनीयं यत् तस्मिन् पुरुषे पूर्वं देवता पुरुष प्रसादादिजन्यम् अदृष्टं यासीत्, इदानीं व्युत्पत्त्यभ्यासो जातो, अतः एतेषां त्रयाणां संबंधः जातः, तदा प्रतिभा उत्पन्ना। अतः प्रतिभां प्रति शक्ति व्युत्पत्त्यभ्यासानां कारणतां ये मम्मटादयः वदन्ति, तेषां मते एवं वक्तुं शक्यते एतादृशे स्थले। एतादृशः यदि पूर्वपक्षः उत्थापितः भवति तदा तस्य निराकरणाय पृथक् कारणतावादी पंडितराज जगन्नाथ वदति नहीं, अदृष्टम एव केवलं प्रतिभाजनने अलम वर्तते। व्युत्पत्त्यभ्यासो अपि समुदितो प्रतिभाजनने अलम समर्थोऽस्तः। तो यदि व्युत्पत्त्यभ्यासाभ्यां प्रागपि अदृष्टस्य स्वीकारः भवति, तदा व्युत्पत्त्यभ्यासाभ्यां प्रागपि तस्याः प्रतिभायाः उत्पत्तिः भवेत्। व्युत्पत्त्यभ्यासाभ्यां पूर्वमपि तददृष्टवशात् प्रतिभया भाव्यम्, किंतु तथा न भवति। अतः व्युत्पत्त्यभ्यास जन्य प्रतिभास्थले तां प्रतिभां प्रति जनकत्वेन अदृष्टस्यापि स्वीकारः उचितः नास्ति। तदेव उच्यते कि तत्रापि तत्रयपि व्युत्पत्त्यभ्यासानंतर जायमान प्रतिभास्थलेपि अदृष्टस्य अंगीकारे प्रागपि ताभ्यां व्युत्पत्त्यभ्यासाभ्यां प्राक्यपि पूर्वमपि तस्याः प्रतिभायाः प्रसक्तेः उत्पत्ति प्रसंगात्। अतः व्युत्पत्त्यभ्यासो एव तत्र कारणत्वेन कल्पनीयो, न तो अदृष्टस्यापि तत्र कारणता स्वीकरणीया।
पुनः पूर्वपक्षः भवति यत् व्युत्पत्त्यभ्यासस्थले यत्र प्रतिभा जन्यते तत्र पूर्वम् अदृष्टम् अस्ति, किंतु केवलं तत् अदृष्टं प्रतिभा जनने समर्थं न भवति। यतो हि तत्र कल्प्यते किंचित अदृष्टान्तरं तत्र वर्तते, दूरदृष्टं वर्तते, यत् दूरदृष्टं देवता महापुरुष प्रसादादि जन्यम अदृष्टम प्रतिभा जनने प्रतिबध्नाति। अतः अदृष्टान्तरं तत्र प्रतिबंधकं भवति। अतः व्युत्पत्त्यभ्यास स्थलेपि पूर्वम् अदृष्टं तु अस्ति प्रतिभाजनकम् अदृष्टं, किंतु व्युत्पत्त्यभ्यासाभ्यां प्राक् तद अदृष्टं प्रतिभां न जनयति। तत्र कारणम् अस्ति किंचित अदृष्टान्तरम् अर्थात दूरदृष्टं पाप विशेषः वर्तते, स पुण्य विशेष रूपम् अदृष्टं प्रतिभा जनने प्रतिबध्नाति, प्रतिबंधकम् अस्ति इति पूर्वपक्षः अस्ति। तं पूर्वपक्षम् अनेन वाक्येन उपस्थापितम् अस्ति। न च तत्र प्रतिभायाः प्रतिबंधकम् अदृष्टान्तरं कल्प्यम्। तत्र व्युत्पत्त्यभ्यासस्थले व्युत्पत्त्यभ्यासाभ्यां प्राक् अदृष्टस्य सत्वेपि प्रतिभायाः प्रतिबंधकम् अदृष्टान्तरम् अन्यतदृष्टं पापरूपम् अदृष्टं कल्पनीयम् इति न च वाच्यम् इति न वक्तव्यम्, एवं न कथनीयम्। तत्र हेतु दीयते कि तादृशानि अनेकानि स्थलानि सन्ति यत्र व्युत्पत्त्यभ्यासाभ्याम् अनन्तरं प्रतिभायाः जन्म दृश्यते। तादृशेषु सर्वेषु स्थलेषु द्विविधम् अदृष्टं स्वीकरणीयं भवति। एकं तु अदृष्टं प्रतिभायाः जनकम्, अपरम् अदृष्टं प्रतिभायाः प्रतिबंधकं वर्तते। तर्हि एतादृशस्थले अदृष्टद्वयस्य कल्पनायाः अपेक्षया प्रतिभां प्रति व्युत्पत्त्यभ्यासयोः एव कारणता कल्पनीया। एतयोः एव कारणत्व कल्पने लाघवं वर्तते। यतो हि एकं प्रतिभां प्रति एकस्य स्वदृष्टस्य कल्पना कर्तव्या, पुनः प्रतिभायाः प्रतिबंधकस्य दूरदृष्टस्य कल्पना कर्तव्या, पुनः व्युत्पत्त्यभ्यासयोः
कल्पना कर्तव्या कि व्युत्पत्त्यभ्यासाभ्याम दूरदृष्टम यत वर्तते प्रतिबंधकम तत् अपसार्यते। तब व्युत्पत्त्यभ्यासयोः प्रतिबंधका दृष्टस्य अपसारकत्वम कल्पनीयम भवति। इत्थम गौरवम भवति। विविधानि अदृष्टानि कल्पनीयानि व्युत्पत्त्यभ्यासयोः अपि कारणता कल्पनीया तत्रापि प्रतिबंधका भावद्वारा प्रतिबंधकापसारणद्वारा कल्पनीया। तदेव उच्यते अनेन वाक्येन तादृशानेकस्थलगत अदृष्टद्वय कल्पनापेक्षया। तादृशानि अनेकानि यानि स्थलानि सन्ति यत्र कीदृशानि स्थलानि यत्र व्युत्पत्त्यभ्यासाभ्याम अनन्तरं प्रतिभा उत्पद्यते। तत्तादृशानि अनेकानि स्थलानि गतम तादृशानेकस्थलेषु विद्यमानं यत् वर्तते अदृष्टद्वयम्। एकं प्रतिभायाः जनकम् अपरं प्रतिबंधकम्। तो अदृष्टद्वयस्य कल्पनापेक्षया कल्पनायाः अपेक्षया क्लृप्तयोः व्युत्पत्त्यभ्यासयोः एव प्रतिभा हेतुत्व कल्पने लाघवात्। क्लृप्तौ जो व्युत्पत्त्यभ्यासौ तयोः एव प्रतिभा हेतुत्व कल्पने लाघवम् अस्ति। अत्र गौरवं भवति प्रतिबंधकम् अदृष्टं कल्पनीयम् प्रतिभायाः जनकम् अदृष्टं कल्पनीयम् व्युत्पत्त्यभ्यासाभ्याम प्रतिबंधकस्य अदृष्टस्य नाशः स्वीकरणीयः। किंच व्युत्पत्त्यभ्यासयोः प्रतिभां प्रत्येव कारणता कल्पिता अस्ति न तु व्युत्पत्त्यभ्यासयोः दुर्दृष्टनाशं प्रति कारणता कल्पिता अस्ति प्राचीनैः आचार्यैः। क्लृप्तयोः व्युत्पत्त्यभ्यासयोः इव प्रतिभा हेतुत्व कल्पने लाघवं वर्तते। अग्रे पंक्ति अस्ति अतः प्रागुक्त सरणिः एव ज्यायसी। पूर्वोक्ता जा सरणी वर्तते पद्धति सा एव श्रेष्ठा अस्ति। का सा सरणी अस्ति पद्धति नियमः तो एषा सरणी अस्ति क्वचित् प्रतिभां प्रति अदृष्ट विशेषः कारणम् क्वचित् प्रतिभां प्रति व्युत्पत्त्यभ्यासौ कारणम्। न तो अदृष्ट व्युत्पत्त्यभ्यासानां समुदितानां
मिलितानाम एव प्रतिभां प्रति कारणत्वं स्वीकरणीयम्। अदृष्ट विशेषः व्युत्पत्तिः अभ्यासश्च एते त्रयः मिलित्वा एव प्रतिभां जनयन्ति इति न स्वीकरणीयम्। यथा मम्मटादिभिः विहितम्। पूर्वमपि प्रतिपादितं यत् शक्तिर्निपुणता लोक इति कारिकया शक्ति निपुणताभ्यासानां समुदितानां येषां प्रतिभां प्रत्येव कारणता उच्यते। अतएव शक्ति शब्दस्य विवरणे मम्मटेन उक्तं शक्तिः संस्कार विशेषः अस्ति। शक्ति संस्कार विशेषः यां विना काव्यं न प्रसरेत प्रसृतम उपहसनीयं स्यात् इत्यादि। पंडित राजा वदति नहीं प्रतिभां प्रति क्वचित् शक्ति विलक्षणा दृष्टम विलक्षण संस्कार विशेषः अदृष्टम एव कारणम् अस्ति। क्वचिच्च व्युत्पत्त्यभ्यासो अत्र नागेश भट्टः समुदित कारणतावादं समर्थयन् वदति यत् शक्ति निपुणता व्युत्पत्त्य शक्ति निपुणताभ्यासत्रय जन्या समुदिते तत्रयजन्या प्रतिभा अतीव विलक्षणा भवति। अतः समुदित कारणतावादः अपि समीचीनः इति मर्म प्रकाशे प्रकाशितम्। अस्तु तत्र न गम्यते। मूलं यदस्ति तत् मूलस्य अभिप्रायः प्रतिभां प्रति क्वचित् अदृष्ट विशेषस्य क्वचिच्च व्युत्पत्त्यभ्यासयोः कारणता अस्ति। इदानीं पुनः एकः पूर्वपक्षः भवति। इत्थं प्रतिभां प्रति क्वचन अदृष्ट विशेषः कारणम् अस्ति, क्वचन व्युत्पत्त्यभ्यासौ च। इत्थं यत्र अदृष्ट विशेषः अस्ति तत्र अदृष्ट विशेषेण प्रतिभा जन्यते, किंतु तत्र व्युत्पत्त्यभ्यासो न स्तः। तद् व्युत्पत्त्यभ्यासाभावेपि तत्र प्रतिभोत्पत्ति ही जाता अदृष्टवशात्। अतः व्युत्पत्त्यभ्यासयोः प्रतिभां प्रति या कारणता कल्पिता वर्तते तत्र व्यतिरेक व्यभिचारः भवति। तदभावेपि तत्सत्वं व्यतिरेक व्यभिचारः। तर्हि व्युत्पत्त्यभ्यासाभावेपि अदृष्टस्थले प्रतिभोत्पत्ति भवति। अतः व्युत्पत्त्यभ्यासस्य प्रतिभां प्रति प्रतिभात्वावच्छिन्नं प्रति कारणता या वर्तते तर्हि
सा कारणता व्यतिरेक व्यभिचारेण खंडिता भवति। एवं यत्र व्युत्पत्त्यभ्यासयोः स्थले व्युत्पत्त्यभ्यासाभ्यां प्रतिभा जन्यते तत्र अदृष्ट विशेषः नास्ति। अतः अदृष्ट विशेषस्य अभावेपि तत्र व्युत्पत्त्यभ्यासाभ्यां प्रतिभारूपं कार्यं जातम्। अतः तदभावेपि तत्सत्त्वम् इति नियमेन अदृष्ट विशेषस्य प्रतिभां प्रति यः कार्यकारण भावः वर्तते तत्र व्यतिरेक व्यभिचारः उपस्थितः भवति। तो यत्र व्यभिचारः उपस्थितः भवति तत्र कार्यकारण भावः विघटितः भवति, कार्यकारण भावः न स्वीक्रियते। एवं तर्हि पृथक पृथक कारणतावादी यह वर्तते रसगंगाधरकारः तस्य मते व्यभिचारः व्यतिरेक व्यभिचारः आगच्छति इति पूर्वपक्षः वर्तते। एतादृशं अभिप्रायं मनसि निधाय पंडित राजा अग्रिमां पंक्तिं लिखति। तादृशादृष्टस्य तादृशव्युत्पत्त्यभ्यासयोश्च प्रतिभागतं वैलक्षण्यं कार्यतावच्छेदकम् अतो न व्यभिचारः। अभिप्रायः वर्तते अदृष्ट विशेषेण या प्रतिभा जन्यते तस्यां प्रतिभायां व्युत्पत्त्यभ्यासजन्य प्रतिभायाः अपेक्षया वैलक्षण्यं भवति, भिन्नता भवति। अदृष्ट विशेषजन्या प्रतिभा विलक्षणा भिन्ना भवति। एवं व्युत्पत्त्यभ्यासजन्या प्रतिभा भिन्ना भवति। एकस्याम् अदृष्ट विशेषजन्यत्वम् अपरस्यां व्युत्पत्त्यभ्यासजन्यत्वं वर्तते। तब प्रतिभागतं यद वैलक्षण्यं वर्तते, विलक्षणता या वर्तते, यह भेदः वर्तते। स एव कार्यतायाः अवच्छेदकः स्वीकरणीयः। तर्हि एवं कल्पनीयम् अदृष्ट विशेषेण अदृष्ट विशेषस्य अव्यवधानेन या प्रतिभा जन्यते तां प्रतिभां प्रति अदृष्ट विशेषः कारणम्। एवं अदृष्ट विशेषाव्यवहितत्वम्
प्रतिभायां स्वीकरणीयम्। तर्हि अदृष्ट विशेषा व्यवहित प्रतिभां प्रति अदृष्ट विशेषः कारणं व्युत्पत्त्यभ्यासा व्यवहित प्रतिभां प्रति व्युत्पत्त्यभ्यासौ कारणम्। इत्थं प्रतिभायाम् अव्यवहितोत्तरत्वस्य निवेशः विधीयते, तेन व्यभिचारः न भवति। अर्थात अदृष्ट विशेषः अन्यां प्रतिभां प्रति कारणं वर्तते व्युत्पत्त्यभ्यासौ, अन्यां प्रतिभां प्रति च कारणं भवतः। प्रतिभा वर्तते कार्यम, तत्र भवति कार्यता। अतः कार्यतायाः अवच्छेदकम् अत्र प्रतिभात्वं न स्वीक्रियते, अपितु प्रतिभात्व व्याप्यं यत् वैलक्षण्यं प्रतिभायाम् अस्ति तदेव अवच्छेदकं स्वीक्रियते। तो कार्यतावच्छेदकम् अत्र वैलक्षण्यम् एव स्वीकार्यं न तो प्रतिभात्वम्। यतो हि प्रतिभात्वं यदि कार्यतावच्छेदकं स्वीक्रियते तर्हि पूर्वोक्तः व्यतिरेक व्यभिचारः समापतति। सरलतया वक्तुं शक्यते यत् अदृष्ट विशेषः विलक्षणां प्रतिभां जनयति, तो विलक्षण प्रतिभां प्रति अदृष्ट विशेषस्य कारणता वर्तते। एवं विलक्षण प्रतिभां प्रति व्युत्पत्त्यभ्यासयोः कारणता अस्ति। एवं प्रतिभात्व व्याप्यम वैलक्षण्यम यत् वर्तते तदेव कार्यतावच्छेदकम् अस्ति। यथा तृणारणी मणिन्यायः प्रवर्तते, बहनीं प्रति तृणमपि कारणम् अस्ति, तर्हि तारणः बहनी भवति, मणिजः बहनी भवति। तत्र तारणः यः वर्तते बहनिः, तृणजन्यः यः बहनिः अस्ति तं प्रति तृणं कारणं भवति। एतादृशस्थले बहनित्व व्याप्यं किमपि अन्यत् अवच्छेदकं कार्यतायाः कल्प्यते। इत्थं प्रतिभात्व व्याप्यं अत्र जातिद्वयं स्वीकरणीयम्। तेन प्रतिभागता या कारणता एतादृश वैलक्षण्येन अवच्छिन्ना वर्तते, तादृश वैलक्षण्यं प्रति क्वचित् व्युत्पत्त्यभ्यासो क्वचित् च अदृष्ट विशेषः कारणं भवति। अत्र विशेष रूपेण
विचारः कृतः अस्ति, अतः तत्र गभीरे दर्शने न प्रविश्यते। अत्र पंक्तेः एष एव अभिप्रायः। प्रतिभा या अदृष्ट विशेष जन्या सा भिन्ना एवं च व्युत्पत्त्यभ्यास जन्या भिन्ना वर्तते। न तु अदृष्ट विशेषस्य प्रतिभात्वावच्छिन्नम् अर्थात् सकलाः प्रतिभा प्रति कारणत्वं नास्ति। एवं व्युत्पत्त्यभ्यासयोः सकलाः प्रतिभा प्रति कारणत्वं नास्ति। तादृशा दृष्टस्य तादृशस्य दृष्टस्य तादृश व्युत्पत्त्यभ्यासयोश्च प्रतिभागतं वैलक्षण्यम् एव कार्यतावच्छेदकम् अस्ति, अतः न व्यभिचारः इति पंक्तेः एषोऽभिप्रायः। इत्थमेव प्रतिभा वर्तते कवितायाः कारणम्। तर्हि कवितायाः कारणता या प्रतिभायां वर्तते, तत्र कारणतायाः अवच्छेदकं तु प्रतिभात्वं स्वीकार्यम्। प्रतिभात्वं कारणतायाः अवच्छेदकम्। या कापि प्रतिभा भवेत् काव्यं जनयति, अन्यथा तत्रापि व्यभिचारः भवेत्। अदृष्टजन्य प्रतिभा काव्यं प्रति कारणम्, व्युत्पत्त्यभ्यासजन्या प्रतिभा काव्यं प्रति कारणम्। तर्हि अदृष्ट विशेषजन्य प्रतिभास्थले तया प्रतिभया काव्यं जन्यते, किंतु तत्र व्युत्पत्त्यभ्यासजन्य प्रतिभायाः अभावः अस्ति। अतः अस्याः प्रतिभायाः अभावेपि काव्यरूप कार्योत्पत्तेः तत्र व्यतिरेक व्यभिचारः आगतः। एवमेव व्युत्पत्त्यभ्यास जन्य प्रतिभास्थले अदृष्ट विशेषजन्य प्रतिभा नास्ति। अतः अदृष्टजन्य प्रतिभायाः भावेपि काव्य रूप कार्योत्पत्तेः व्यतिरेक व्यभिचारः उपस्थितः। किंतु यदा प्रतिभात्वं प्रतिभागतं प्रतिभा या कापि भवेत्, येन केनापि जन्या भवेत्, किंतु प्रतिभागतं प्रतिभात्वं यत् वर्तते तत्तु एकम्। प्रतिभा काव्यं प्रति कारणं, सा या कापि प्रतिभा भवतु। काव्य कारणता या प्रतिभायां वर्तते तस्याः अवच्छेदकं प्रतिभात्वं स्वीकरणीयम्। प्रतिभात्वं पंक्तिः अस्ति, प्रतिभात्वं च कवितायाः कारणतावच्छेदकम् इति न
अत्रापि सह, सह अर्थात व्यतिरेक व्यभिचारः अत्र नास्ति। अथवा पुनः समाधानांतरं दीयते यत् कवितायाः कविता कारणतायाः अवच्छेदकं प्रतिभात्वं यदि न स्वीक्रियते न स्वीक्रियताम, किंतु प्रतिभागतम यत् वैलक्षण्यं वर्तते तदेव कविता कारणतायाः अवच्छेदकं स्वीकरणीयम्। अस्य अभिप्रायः जातः कि व्युत्पत्त्यभ्यासजन्या प्रतिभा विलक्षणं भिन्नं काव्यं जनयति, एवं अदृष्ट विशेषजन्या प्रतिभा भिन्नं काव्यं जनयति। अदृष्ट विशेषज प्रतिभाजन्ये काव्ये व्युत्पत्त्यभ्यास जन्य प्रतिभा जन्य काव्यापेक्षया वैलक्षण्यम् अस्ति। एवमेव व्युत्पत्त्यभ्यास जन्य प्रतिभा जन्य काव्ये अदृष्ट विशेषजन्य प्रतिभाजन्य काव्यात् वैलक्षण्यं वर्तते। व्युत्पत्त्यभ्यासजन्या प्रतिभा अन्यत् काव्यं जनयति, अदृष्ट विशेषजन्या प्रतिभा अन्यत् काव्यं जनयति। एवं प्रतिभायाः भेदः व्युत्पत्त्यभ्यासजन्यत्वेन अदृष्ट विशेषजन्यत्वेनैव च भेदः न करणीयः, अपितु कार्यं दृष्ट्वापि प्रतिभायाः भेदाः करणीयाः। उत्तमा या प्रतिभा भवति सा उत्तमोत्तमा या प्रतिभा भवति सा उत्तमोत्तमं काव्यं जनयति, या उत्तमा सा उत्तमं जनयति, या मध्यमा सा मध्यमं काव्यं जनयति, या वर्तते अधमा सा अधमं काव्यं जनयति। अग्रे काव्यस्य पंचभेदाः प्रतिपादिताः। तर्हि तत्रापि स्वीकरणीयम् उत्तम काव्यं प्रति प्रतिभागतम उत्तमत्वम् एव कारणतायाः अवच्छेदकं वर्तते। उत्तमत्वं न तु केवलं प्रतिभात्वम्। उत्तमोत्तम काव्यं प्रति प्रतिभागतम उत्तमोत्तमत्वम् एव काव्यकारणतायाः अवच्छेदकं स्वीकरणीयम्। तदेव उच्यते प्रतिभात्वं च कवितायाः कारणतावच्छेदकम् प्रतिभागत वैलक्षण्यम् एव वा विलक्षण काव्यं प्रति इति न अत्रापि सह सह द्वयोः प्रतिभयोः व्यतिरेक व्यभिचारः न भवति। इदानीं पुनः अन्यं पूर्वपक्षम् उपस्थापयति।
क्वचित दृश्यते यत् कश्चित् बहु प्रयत्नं करोति, बहूनि शास्त्राणि बहून् लोकान् च अनुभवति, तत्र व्युत्पत्तिः अस्ति। एवं अभ्यासः अपि तेन बहु विधीयते, तथापि तत्र प्रतिभा न भवति। एतादृशः अनेके दृश्यन्ते। तत्र तु व्युत्पत्त्यभ्यासयोः सत्वेपि प्रतिभारूप कार्यस्य उत्पत्तिः न भवति। तत्सत्वेपि तस्य अभावः इति अन्वय व्यभिचारः उच्यते। त एवं व्युत्पत्त्यभ्यासयोः प्रतिभां प्रति या कारणता कल्पिता अस्ति, तत्र कथं वक्तुं शक्यते यत् व्युत्पत्त्यभ्यासाभ्यां प्रतिभायाः जन्म भवत्येव इति। इति पूर्वपक्षः अस्ति। तो पूर्वपक्षस्य उपस्थापिका पंक्तिः अस्ति, न च सतोः अपि व्युत्पत्त्यभ्यासयोः, विद्यमानयोः अपि व्युत्पत्त्यभ्यासयोः यत्र न प्रतिभोत्पत्तिः भवति, तत्र अन्वय व्यभिचारः इति न वाच्यम् इति न वक्तव्यम्। पंडित राजा वदति एवं पूर्वपक्ष न करणीयः कि व्युत्पत्त्यभ्यास सत्वेपि प्रतिभायाः अनुत्पत्तेः अन्वय व्यभिचारः समापतितः। तत्र वदति केवलौ व्युत्पत्त्यभ्यासौ न प्रतिभायाः कारणम्, व्युत्पत्तौ अभ्यासे च किमपि वैलक्षण्यं विवक्षितम्। या व्युत्पत्तिः विलक्षणा भवति, यह अभ्यासः काव्यज्ञ शिक्षाजन्यत्वेन विलक्षणः भवति, काव्यज्ञ शिक्षया अभ्यासः। एवं व्युत्पत्तिः अपि काव्यज्ञ शिक्षया करणीया इति प्रतीयते कि एतत् पठनीयम्, एतत् ज्ञातव्यम्, एतत् ज्ञातव्यम्, तदा प्रतिभा भविष्यति, काव्यं कर्तुं शक्तः त्वं भविष्यसि। अतएव प्रारंभे उक्तं विलक्षण व्युत्पत्त्यभ्यासो क्वचित् प्रतिभां प्रति कारणम्। तो यत्र व्युत्पत्त्यभ्यासो स्तः किन्तु तयोः तादृशं वैलक्षण्यं नास्ति, काव्यज्ञ शिक्षाजन्यत्वादि नास्ति, तत्र उच्यते तत्र तयोः तादृश वैलक्षण्ये मानाभावेन, तादृश वैलक्षण्यं नास्ति इति कल्पनीयम्। तो तादृश वैलक्षण्ये प्रमाणस्य अभावाभावेन, मानस्य प्रमाणस्य अभावेन कारणतावच्छेदका नवच्छिन्नत्वात्। एवं अत्र प्रतिभा वर्तते कार्या, तन्निष्ठ कार्यता निरूपिता कारणता व्युत्पत्त्यभ्यासयो स्वीकरणीया। तस्याः कारणतायाः अवच्छेदकं केवलं व्युत्पत्तित्वं नास्ति, केवलम् अभ्यासत्वं नास्ति, सकलः अभ्यासः, सर्वे अभ्यासाः, सर्वाः व्युत्पत्तयश्च प्रतिभां न जनयन्ति।
अपितु विलक्षणा व्युत्पत्ति ही, तो व्युत्पत्तौ व्युत्पत्तित्व धर्म अपि अस्ति एवं वैलक्षण्य रूप धर्म अस्ति, अभ्यासे अभ्यासत्व धर्म अस्ति एवं तत्र वैलक्षण्यम अपि वर्तते, विलक्षण अभ्यास इति उच्यते। तद वैलक्षण्यम एव कारणतायाः अवच्छेदकं भवति। अतः केवल व्युत्पत्त्यभ्यास निष्ठा जा वर्तते कारणता, सा वस्तुतः कारणतायाः अवच्छेदकः वर्तते, अवच्छेदकः धर्मः वैलक्षण्य रूपः धर्मः तेन अवच्छिन्ना नास्ति कारणता। अतः तत्र केवलाभ्यां व्युत्पत्त्यभ्यासाभ्यां प्रतिभोत्पत्ति ही न भवति। कारणतावच्छेदकेन कारणतायाः अवच्छेदकं यत् वर्तते तादृशं वैलक्षण्यं तेन अनवच्छिन्नत्वात् व्युत्पत्त्यभ्यासयोः अविशिष्टत्वात् तत्र न प्रतिभोत्पत्ति ही, अथवा विलक्षण शब्दः न निवेशनीयः। व्युत्पत्त्यभ्यासौ प्रतिभां प्रति कारणम् इत्येव वक्तव्यम्। तर्हि कथं व्युत्पत्त्यभ्यासयोः सतोः अपि न प्रतिभोत्पत्तिः इति पूर्वपक्षः यथावत् स्थितः भवति, तस्य कृते उत्तरान्तरं दीयते, अन्यत् उत्तरं दीयते कि यत्र व्युत्पत्त्यभ्यासो अस्तः तत्र प्रतिभा नोदेति एतेन कल्प्यते यत् तत्र पाप विशेषः कश्चित् अस्ति, स पाप विशेषः व्युत्पत्त्यभ्यासौ प्रतिभां जनयितुं प्रतिबध्नाति। तो एकः पक्षः विलक्षणा व्युत्पत्ति विलक्षणः अभ्यासः प्रतिभां प्रति कारणम्, अपरः पक्षः मास्तु वैलक्षण्यस्य निवेशः अपितु व्युत्पत्त्यभ्यासौ कारणम् इत्येव स्वीक्रियताम्। कारणतावच्छेदकं व्युत्पत्त्यभ्यासो भयत्वं स्वीकरणीयम्, किंतु तथापि यदि न प्रतिभोत्पद्यते तर्हि तत्र कल्पना करणीया कि प्रतिबंधक रूपेण तत्र पाप विशेषः वर्तते। तब पाप विशेषस्य तत्र प्रतिबंधकत्व कल्पनात् वा तत्र कुत्र यत्र व्युत्पत्त्यभ्यासो अस्तः किंतु प्रतिभा न भवति तत्र पाप विशेषस्य प्रतिबंधकत्वस्य कल्पनात् वा न दोषः। न दोषः कः दोषः? अन्वय व्यभिचार रूपः दोषः नास्ति। तत्र सर्वे स्वीकुर्वन्ति यत् कारणं कार्यं तदैव जनयति यदा तत्र प्रतिबंधकं न भवति। प्रतिबंधकाभावः यः वर्तते, विघ्नाभावः यः वर्तते, सोऽपि कार्यं प्रति कारणं भवति। तत् प्रतिबंधका भावः यः अस्ति तस्य कारणता तैः अपि आलंकारिकैः स्वीकरणीया। ये प्रतिभां प्रति अदृष्ट व्युत्पत्त्यभ्यासानां मिलितानाम् एव कारणतां स्वीकुर्वन्ति। किंच ये वामनादयः
शक्तिम अर्थात अदृष्ट विशेषम एव प्रतिभां प्रति कारणम स्वीकुर्वन्ति। वामनेन शक्ति ही एव प्रतिभानस्य कारणत्वेन स्वीकृता कि शक्त्या संस्कार विशेष रूपेण अदृष्टेन एव प्रतिभा जन्यते। तर्हि शक्ति मात्र हेतुतावादिनः ये सन्ति अदृष्ट विशेषस्य प्रतिभां प्रति हेतुताम् अदृष्ट विशेषस्यैव हेतुतां कारणतां ये वामनादयः वदन्ति प्रतिभां प्रति कारणतां वदन्ति तैः अपि स्वीकृतम् एव स्वीकरणीयम् एव यत् प्रतिबन्धकाभावः यदा भवति तदैव शक्तिः अदृष्ट विशेषः प्रतिभां जनयति। एवं समुदित कारणतावादिनः ये मम्मटादयः सन्ति प्रतिभां प्रति शक्ति निपुणताभ्यासानां समुदितानां ये कारणतां वदन्ति तैः अपि स्वीकरणीयं यत् प्रतिबन्धकाभावः यदा स्यात् तदैव एते समुदिताः शक्त्यादयः प्रतिभां जनयितुम् अलम्। शक्ति मात्रवादिना वामनेनापि स्वीकर्तव्यं यत् शक्तिः अस्ति किन्तु प्रतिभा न भवति तत्र प्रतिबन्धकः भवेत्। प्रतिबन्धकाभावस्य कारणता समुदित कारणतावादिनाम् अपि मते एवं च शक्ति मात्र हेतुतावादिनां मते अविशिष्टा वर्तते। अग्रिमा पंक्ति अस्ति कि प्रतिबंधका भावस्य च कारणता समुदित शक्त्यादि त्रय हेतुतावादिना समुदितानां शक्त्यादीनां यत् त्रयं वर्तते तस्य त्रयस्य हेतुतां वक्तुं शीलाः ये सन्ति। तो हेतुतावादिनः मम्मटादीनाम् एवं च शक्तिमात्र हेतुतावादिनः ये सन्ति तेषां तो समुदित शक्त्यादि त्रय हेतुतावादिनः वादिनः इति षष्ठी स्वीकरणीया कि तस्य मतेपि एवं शक्ति मात्र हेतुतावादिनः वामनादेः मतेपि प्रतिबंधका भावस्य कारणता अविशिष्टा वर्तते साधारणी वर्तते। प्रतिबंधका भावस्य कार्यं प्रति कारणतायां न कश्चन विवादः। अहमपि स्वीकरोमि कि व्युत्पत्त्यभ्यासो भवतः किन्तु प्रतिबंधकस्य सत्वेन कार्यं न भवति तो प्रतिबंधका भावरूपं कारणं तत्र नास्ति। प्रतिबंधका भाव विशिष्टो एव व्युत्पत्त्यभ्यासो प्रतिभां जनयतः। कश्चित् धावितुम् इच्छति किन्तु धावनस्य शक्तिः तत्र वर्तते किन्तु कश्चित् प्रतिबंधकः तस्य पदं यदि गृह्णाति तर्हि धावनं न भवति और प्रतिबंधकः यः वर्तते स अपसार्यते पदग्रहणं निवर्तते तदा धावनं भवति। लोके दृश्यते यत् कश्चित् कविः पूर्वं बहूनि काव्यानि रचितवान् तस्य प्रसिद्धिं दृष्ट्वा तस्य कश्चित् प्रतिवादी यः विरोधी वर्तते स
मंत्र सिद्धिम जानाति मंत्रेण तस्य वाक् स्तंभः क्रियते तदा स काव्यं कर्तुं न प्रभवति तस्य शब्दाः प्रतिबद्धाः भवन्ति। किंतु यदा पुनः वाक्स्तंभः निवर्तते तदा पुनः प्रतिभा उदेति कार्यं भवति। तो मध्ये मंत्रादि प्रभावेन मंत्रेण औषधेन च मंत्रस्य औषधस्य वा प्रभावेन प्रतिभायाः प्रतिबंधनम दृश्यते इत्थं प्रतिबंधकत्वे कार्यं न भवति। तदेव उच्यते प्रतिवादिना मंत्रादिभिः कृते वाक्स्तंभे कृते सति आजीवनं न वाक्स्तंभः अस्ति अपितु कतिपय दिवसव्यापिनी। यह वाक्स्तंभः कतिपय दिवसान् व्याप्नोति तस्मिन् वाक्स्तंभे विहितानेक प्रबन्धस्यापि विहिताः अनेके प्रबन्धाः येन तस्यापि कवेः काव्यानुदयस्य दर्शनात् काव्यस्य अनुदयस्य दर्शनं भवति। काव्यं कर्तुं स समर्थानः एतेन सिद्ध्यति यत् प्रतिबन्धका भावः अपि कारणं भवति। इत्थं काव्य कारणाधिकरणं पूर्णताम् एति अत्र पंडितराजेन काव्यस्य कारणं प्रतिभा विचारिता। प्रतिभा कायस्ति प्रतिभात्वं तद्गतं जाति विशेषः वर्तते अथवा सखंडोपाधि अस्ति अथवा खंडोपाधि अस्ति इति विषये एवं प्रतिभायाः कारणं किं वर्तते तर्हि पंडितराज मते प्रतिभायाः कारणं क्वचित् अदृष्ट विशेषः भवति क्वचित् विलक्षणो व्युत्पत्त्यभ्यासो अथवा व्युत्पत्त्यभ्यास मात्रं कारणम् इति निष्कर्षः भवति। काव्य कारण निरूपण प्रसंगे शक्ति शब्दः प्रयुक्तः एवं शक्ति शब्देन स संस्कार विशेषः यदृष्ट विशेषः एव अर्थः विवक्षितः अत्र अस्ति। क्वचित् शक्ति शब्दस्य व्याख्यानं यत् प्रतिभा इति दृश्यते तत्र प्रतीयते यत् शक्ति शब्दः तत्र लक्षणया प्रतिभायां प्रयुक्तः वर्तते यतो हि शक्तिः यदृष्ट विशेषः प्रतिभायाः जनकं वर्तते अतः कारणेन भेदः कार्ये उपचरितः भवति तेन प्रतिभापि शक्ति शब्देन क्वचन अभिहिता अस्ति किंतु शक्ति शब्देन एतद् व्याख्यान द्वारा स्पष्टी भवति यत् अदृष्ट विशेषः मम्मटोपि संस्कार विशेषः इति वदति। अस्तु अद्य रसगंगाधरे काव्य कारणाधिकरणं पूर्णम्।